निर्भया भव चतुरश्रोगधीरात्मा विदिशोव्यादिशोऽधिशः अनादे भूर्भुवो लक्ष्मी सुमेधो रुचिरात्मतः जन्मो जन्मजन्मादिर्भीमो भीमपराक्रमः आधारविजयोदाता पुष्पहासप्रजागरः ऊर्ध्वगासत्वराचार प्राणः प्रणः प्रमाणं प्राणनिलयः प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरातिगः पूर्ववासस्तरुस्तार सविता प्रपितामह यज्ञो यज्ञपतिर्यजवा यज्ञाङ्गो यज्ञवाहनः यज्ञवृत्यज्ञयज्ञकी यज्ञभुग्यज्ञसाधनः यज्ञाङ्गविद्यज्ञमुह्य मन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनसृष्टा क्षितिशापापनाशनः शङ्खवृन्दन्नकी चक्री शारगधर्वागदाधर प्रधानपाणिलक्ष्योऽभ्यः सर्वप्राणायुधः श्री सर्वप्राणायुधः ॐ नमः इति मानवाली गधीशांगी शंखी चक्री चनंदकी श्रीमान नारायणो विश्वर वासुदेवोऽभिरक्षतु मानवाली गधीशांगी शंखी चक्री चनंदकी श्रीमान नारायणो विश्वर वासुदेवोऽभिरक्षतु मानवाली गधीशांगी शंखी चक्री चनंदकी श्रीमान नारायणो विश्वर वासुदेवोऽभिरक्षतु श्री वासुदेवोऽभिरक्षतु ॐ नमः इति फलश्रुतिः गिरिरङ्गिननीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण पीडितां जनिरक्षणया नित्यं यशादीपैकीर्तये नाशुप्राप्तयात्किञ्चित् सोपत्रयः च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योदरसम्पन्नस्य शूद्रसुखमाप्नुयात् धर्माधिप्राप्नुयात् धर्मम् अर्थार्थी च समाप्नुयात् कामानमाप्नुयात् कामी प्रजाकी च आप्नुयात् प्रजा भक्तिमाय सदोखाय सुशक्रतमानस सहस्रं वासुदेवस्य नाम्नां एतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ख्याति प्राधान्यमेव च अचलां श्रेय प्राप्नोति श्रेय प्राप्नोत्तमोत्तमम् नामयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो गतिमान बलरूपा गुणान्वितः रोगान्तो मुच्यते रोगात् बद्धोर्मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येदापन्नः पदः दुर्गाण्यातितरत्याशु पुरुषः पुरुषोत्तमः स्वनामसहस्रेण नित्यं भक्ति समर्पितः वासुदेवाश्रयो मत्तो वासुदेवपरायणः स्थूलो गुणजन्यगुणो महान् भारतस्मास्य प्राग्मत्सो वंशवर्धनः भारभद्रदिवो योगी योगीश सर्वकामदः आश्रमाश्रमणश्याम सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो तमैकानमः अपराजितः सर्वसहो नियन्तानियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मः परायणः अभिप्राय प्रियार्होः प्रियकृतीतिवर्धनः विहाय सकलज्योति सुरुचिरोहतभुक्योः रविर्विलोचनः सूर्य सरितारविलोचनः अनन्तौ लोकभोक्ता सकलौ नैकलो कृतः अनिर्वैणः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनत्वः कपिलव्ययः स्वस्ति स्वस्ति भो स्वस्ति दक्षिणः अरौकाकुण्डली चक्री विक्रमयोगिनशासनः महाबलाहो गोविन्द सुषेण कनकाङ्गलिः गोर्यो कपिलो गहनो गुप्तशक्रगदाधरः वेदास्मङ्गोदरः कृष्णो दृढसङ्कर्षणो सुतः वरुणो वरुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगवानन्दे भगवानी हरायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुरन्वाखण्डमर्षुरवरुणो द्रविणप्रदः दिविस्मत्सर्वदिग्वासो वाचस्पतिरयोनिजः दिशामासामगासाम निर्वाणं वेदजं सन्न्यासकृष्णशान्तो निष्ठा शान्तिपरायणः निष्ठा शान्तिपरायणम् ॐ नमः इति शुभाङ्गशान्तिदस्रष्टा कुमुला कुमलेशयः घोरिलोकोपनिर्गोप्ताक्षमाक्षो विषप्रियः अनिर्भक्तिर्भक्तात्मा संक्षेत्राक्षेमकच्छिवः श्रीवत्सवक्षा श्री
श्रीवास श्रीपति श्रीमदाम्बरः श्रीधा श्रीशा श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छाश्वङ्गा सदानन्दो नन्दे ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्येन्द्र संचयः उदयः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भोक्तिर्विशोकाशो गणाशनः अक्षेष्मानर्चिता कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो विक्रमः कारणेने निहारीय शौरि शूरनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिया हरिः कामदेव कामपाल कामी कान्ताकृतागमः अनिर्देशो परमेश्वर वीरो नन्दो धनञ्जयः ब्रह्मण्य ब्रह्म विवर्चनः ब्रह्मविद ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाधर्मो महाकर्म महातेज महोदयः महाकर्मः महायज्ञो महाहविः स्तवप्रियस्तोत्रं सुधि सौधारणप्रियः पूर्णापूरे कारुण्य पुण्यकीर्तिर्नामयः मनोजमस्ते सकलो वसुरेता वसुप्रदा वसुप्रभो वासुदेवो वसुर्वसुना हविः सद्गति सत्कति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासः सुयामुनः भूतावासो वासुदेव सर्वासु विजयो नरः धर्मः दर्पदो दृप्तो दुर्धलोकापराजितः विश्वमूर्तिर्महामूर्तिर्दरिद्रमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशनाननः एकोनेकासभाका किं यतपदत्मनुत्तमाम् लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमाशून्यः अमानीमानदोमान्यो लोकस्वामेन्द्रलोकमृग सुमेधामेधजोधन्य सत्यमेवाधराधरः तेजो वृषोजुतिधरः सर्वशास्त्राभिताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकृपात् समावृत्तो निवृत्तात्मा दुर्जयोधतिक्रमः दुर्गभो दुर्गभो दुर्गो दुराभासो दुरार्यः शुभङ्गो लोकसारञ्च सुतं दुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताकर्मा उत्तम सुन्दर सुन्दो रत्नभावा सुलोचनः सर्वो वाजजनी सङ्गी जयं सर्वविद्यै सुवर्णबिन्दु